श्री परमात्मने नमः। अथ षोडशोऽध्यायः। दैवासुरसम्पद्विभाग योगः। श्रीभगवानुवाच अभयं शुद्धिः ज्ञानयोगव्यसंस्थितिः ज्ञानं दानं दमस्त यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्वमो सत् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् दया भूदेष्वलो लुब्ध्वम् माधवम् ह्रीरचापलम् तेजः क्षमा धृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदन् दैवीम् अभिजातस्य भारत दम्भो दर्भोऽभिमानश्च क्रोधः पारुष्वमेव च अज्ञानं चापि जातस्य पार्थसम्पदमासुरीं देवी सम्पद्विमोक्षाय निबद्धायासुरीमता माशु च सम्पदस्दैवीम् अभिजातोऽसि पाण्डव द्वौ भूतसर्गो लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जना न विदुरासुराः न शौचन्नापि चाचारः न सत्यन्तेषु विद्यते असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतम् किमन्यत् कामहैतुकम् एतान् दृष्टिमवष्टभ्य नष्टात्मानोपपद्यते प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरम् दम्भमानमदान्विताः मोहात् गृहीत्वा संग्राहान् प्रवदन्ति शुचिव्रताः चिन्तामपरिमेयाञ्च प्रलयान्तामुपाश्रिताः कामोपभोगपरमाः एतावदिति निश्चिताः आशापाशास्तैर्बद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इदमस्तीतमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुः हनिष्ये चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आढ्योऽपि जनवानस्मि पुण्योऽस्ति सदृशो मया यक्ष्ये दास्यामि मोदिष्ये इत्यज्ञान विमोहिताः अनेकचित्त विभ्रान्ताः मोहजालसमावृताः प्रसक्तः कामभोगेषु
पतन्ति नरकेषु च आत्मसम्भाविता स्तब्धाः धनमानमदान्विताः यजन्ते नाम यज्ञैस्त दम्भेनाविधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः मामात्मपरदेहेषु वृद्धि प्रद्विपन्तोऽभ्यसूयकाः तानहं द्विषधः क्रूरान् संसूरेषु नराधमान् क्षिपाण्यस्त्रमशुभान् आसुरीष्वेव योनिषु आसुरीन्योनिमापन्नाः मूढा जन्मनि जन्मनि मामप्राप्यैव कौन्तेय ततो यान्त्यधमां गतिं त्रिविधं नरकस्येदं द्वारन्नाशनमात्मनः कामक्रोधस्तथा लोभः तस्मादेतत्त्रयं त्यजेत् एतैर्विमुक्तः कौन्तेय तमोद्वारैस्तिभिर्नरः आचरस्यात्मनः श्रेयः ततो याति परां गतिम् यं शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिम् तस्माच्शास्त्रं प्रमाणन्ते कार्याकार्यौ व्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमर्हसि ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः। ॐ श्री परमात्मने नमः। अथ सप्तदशोऽध्यायः श्रद्धात्रयविभागयोगः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमोहो रजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देविनां सा स्वभावजा सात्विकी राजसी दैव तामसी चेति तां शृणु सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽयं पुरुषः यो युच्छ्रद्धः एव सः यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः कर्षयन्तः शरीरस्थं बोधग्राममचेतसः माञ्चैवान्तः शरीरस्थं तान् विद्यासुर निश्चयान्
आहारस्त्वपि सर्वस्य त्रिविधो भवति भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु आयुः सत्त्वबल रोग्य सुख प्रीति विवर्धनाः रस्यास्तिक्ता स्थिरा हृद्याः आहाराः सात्विक प्रियाः खट्वं ललवनात्युष्ण तीक्ष्णरूक्षविदायिनः आहारा राजसस्येष्टाः दुःखशोकामयप्रदाः यातयाङ्गतरसं भूतिपर्युषितं च यत् उच्छिष्टमपि चामेद्यं भोजनं तामसप्रियम् अपलाकाङ्क्षिभिर्यज्ञः विधिदृष्टो य इञ्जते यष्टव्यमेवेति मनः सात्विकः अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् इञ्जते भरतश्रेष्ठ नैयज्ञ विद्धिराजसं विधिहीनमसृष्टान्नं मन्त्राहीनमदीक्षणं श्रद्धाविरहितै यज्ञं तामसं परिचक्षते देवाद्विजगद्गुरु प्राज्ञः पूजनं शौचमार्जवं ब्रह्मचर्यमहिंसा च शरीरन्तप उच्यते अनुद्वेगाकरौ वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते मनप्रसादः सौम्यत्वं मौनमात्मविनिग्रहः भावः संशुद्धिरित्येतत् येषां मानसमुच्यते श्रद्धया परया तप्तं तपस्तत्त्रिविधन्नरैः अपलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते सत्त्वकारमनपूजार्थं तपोदम्भेन दैव यत् क्रियते तदिह प्रोक्तं राजसं चलमध्रुवं मूढाग्राहेणात्मनो यत् पीडया क्रियते तपः परस्योत्सादनातौ वा तद्धामसमुदाहृतं दातव्यमिति यद्दानं दीयतेनुपकारिणो देशो काले च पत्रे च तद्दानं सात्विकं स्मृतं यत्तु प्रत्युपकारार्थं फलमद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसंस्मृतम्
अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते कृतमवज्ञानं तद्धामसमुदाहृतम् ॐ तत्सदिति निर्देशः ब्रह्मणस्त्रिविधः स्मृतः ब्राह्मणस्तेन वेदाश्च यज्ञाश्च विहिताः पुरा तस्माधोमित्ययुधाकृत्य तस्माधोमित्युदाहृत्य यज्ञदानतपक्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनां तदित्यनभिसन्धाय फलैर्यज्ञतपक्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः यद्भावे सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रसत्से कर्मणि तथा संशब्दः पार्थयुञ्जते यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते कर्म चैव कर्म चैव तदर्थीयं सदित्येवाभिधीयते अश्रद्धया हुतं दत्तं तमस्तप्तं कृतं च यत् असदित्युज्यते पार्थ न च तत्प्रेत्य नो हि ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः। ॐ श्री परमात्मने नमः। अथ अष्टादशोऽध्यायः मोक्षसंन्यासयोगः। अर्जुन उवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च ऋषिकेश पृथक् केशिनसूदन श्रीभगवानुवाच काम्यानां कर्मणां न्यासं संन्यासं कवयो विदुः सर्वकर्मफलत्यागं राहुस्त्यागौ विचक्षणाः त्यागं जोषविदित्येके कर्म प्राहुर्मनीषिणः यज्ञदानतपः कर्म न त्याज्यमिति चापरे निश्चयं शृणु मे तत्र त्यागो भरतसत्तमः त्यागे भरतसत्तम त्यागो हि पुरुषो व्याघ्र त्रिविधः सम्प्रकीर्तितः यज्ञदानतपः कर्म न त्याजं कार्यमेव तत् यज्ञोदानं तपश्चैव पावनानि मनीषिणाम् एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम् नियतस्य तु संन्यासः कर्मणो नोपपद्यते मोहातस्य परित्यागः तामसः परिकीर्तितः दुःखमित्येव यत्कर्म कायक्लेशभयान् त्यजेत् स कृत्वा राजसं त्यागं नैव
नैवन्त्याह फलं लभेत् कार्यमित्येव यत्कर्म नियतं क्रियतेऽर्जुन संकं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः न द्वेष्य कुशलं कर्म कुशलेनानुसज्जते त्यागी सत्त्वसमाविष्टः मेधावी छिन्न संशयः न हि देहभृता शक्यं त्यक्तुं कर्मण्यशेषतः यस्तु कर्मफलत्यागे सत्यागित्यभिधीयते अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलं भवत्यत्यागिनां प्रीत्य न तु सन्न्यासिनां क्वचित् पञ्चैतानि महाबाहो कारणानि निबोध मे सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानन्तता कर्ता हरणं च पृथक्विधं विविधाश्च पृथक् चेष्टाः दैवं चैवात्र पञ्चमम् शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः न्यायो वा विपरीतो वा पञ्चैते तस्य हेतवः तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यत्यकृतबुद्धित्वात् न स पश्यति दुर्मतिः यस्य नाहङ्कृतो भावः बुद्धिर्यस्य न लिभ्यते अत्वापि स इमान् लोकान् न हन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म कर्तेति त्रिविधं कर्म संग्रहः ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः प्रोच्यते गुणसंख्याने यथा वाच्छृणुतान्यपि सर्वभूतेषु येनैकं भावमव्ययमीक्ष्यते अविभक्तौ विभक्तेषु तज्ज्ञानौ विद्धि सात्विकम् पृथक्त्वेन तु यज्ञानं नानाभावान् पृथक्विधान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानौ विद्धि राजसम् यत्तु कृत्स्नवदेकस्मिन् कार्ये सत्त्वमहैतुकम् अतत्वार्थवदल्पञ्च तद्धामसमुदाहृतं नियतं सङ्गरहितम् अरागद्वेषतः कृतम् अपले प्रेप्सुना कर्म यत्तत् सात्विकमुच्यते यत्तु कर्मप्सुना कर्म साहंकारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतम् अनुबन्धं क्षयं हिंसाम् अनपेक्ष्य च पौरुषं मोहदारभ्यते कर्म यत्तत्तामसमुच्यते मुक्तसङ्गो न हौवादी हृत्युत्साहस्य मन्वितः सिद्ध्यो निर्विकारः कर्ता सात्विक उच्यते रागे कर्मफलप्रेप्सुः
लुब्धो हिंसात्मको शुचिः हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः अयुक्तः प्राकृतस्तब्धः शठो नैष्कृतिकोलसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धिर्भेदन्द्रितिश्चैव गुणतस्त्रिविधं शृणु प्रोच्यमानमशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिञ्च निवृत्तिञ्च कार्याकार्ये भयाभये मन्दं मोक्षं च या वेत्ति बुद्धिः सा पार्थ सात्विकी यया धर्ममधर्मञ्च कार्यञ्च कार्यमेव च अयथावत् प्रजानाति बुद्धिः सा पार्थ राजसी अधर्मं धर्ममिति या मन्यते तमसावृता सर्वार्थान् विपरीतांश्च बुद्धिः सा पार्थ तामसी धृत्या यया धारयते मनः प्राणेन्द्रियक्रियाः योगानव्यभिचारिण्या धृतिः सा पार्थ सात्विकी यया तु धर्मकामार्तान् धृत्या धारयतेऽर्जुन प्रसंगेन फलाकांक्षी धृतिः सा पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति धर्मेधा न विमुञ्चति दुर्मेधाः धृतिः सा पार्थ तामसी सुखं त्रिविधानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासाद्रमते यत्र दुःखान्तं च निगच्छति यत्तदग्रे विषमिव परिणामे मृतोपमं तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजं विषयेन्द्रियसंयोगात् विषयेन्द्रियसंयोगात् यत्तदग्रे मृतोपमं परिणामे विषमिव तत्सुखं राजसं स्मृतं यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमोदोत्तं तत्तामसमुदाहृतं न ददस्ति पृथिव्या वा विदिदे न ददस्ति पृथिव्या वा दिवि देवेषु वा पुनः सत्वं प्रकृतिर्जैर्मुक्तं यथेभिस्यात्रिभिर्गुणैः ब्राह्मणक्षत्रियविषां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः शमोदम्बः समशौचं शान्तिरार्जवमेव च ज्ञानो विज्ञानमासिक्यं ब्रह्मकर्म स्वभावजं शौर्यं तेजो धृतिस्ताक्ष्यं युद्धे चाप्यपलायनं दानमीश्वरभावश्च शास्त्रं कर्म स्वभावजं कृषिको रक्ष्यवाणिज्यं वैश्यकर्म स्वभावजं परिचर्यात्मकं कर्म
शूद्रस्यापि स्वभावजं स्वे स्वे कर्मण्यभिरतः संसिद्धिर्लभते नरः स्वकर्मनिरतः सिद्धिं यथा विन्दति तच्छृणु यत्तः प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यर्च्य सिद्धिर्विन्दति मानवः श्रेयान् स्वधर्मो विगुणः परधर्मा स्वनुष्ठिता स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषमभिनत्यजे सर्वारम्भा हि दोषेण धूमेनाग्निरिवावृताः असक्तबुद्धिः सर्वत्र जितात्मा विगतस्पृहः नैष्कर्म्य सिद्धिं परमा संन्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्ध्या विशुद्धया युक्तः धृत्यात्मानं नियम्य च शब्दादीन् विषयांस् त्यक्त्वा रागद्वेषौ व्युदस्य च विविक्तसेवी लग्वाशी विविक्तसेवी लग्वाशी यतवाक्काय मानसः ज्ञानयोगपरे नित्यं वैराग्यं समुपाश्रितः अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहम् विमुच्य निर्ममः शान्तः ब्रह्मभूयाय कल्पते ब्रह्मभूतः प्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु समः सर्वेषु भूतेषु मद्भक्तिर्लभते परा भक्त्या मामभिजानाति यावान्यश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरं सर्वकर्माण्यपि सदा कुर्वन्यो मद्व्यपाश्रयः मत्प्रसादादवाप्नोति शाश्वतं पदमव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अत चेत्त्वमहङ्कारात् न शोष्यसि विनङ्क्ष्यसि यदङ्कारमाश्रित्य नयोत्स्य इति मन्यसे मिथ्यैष व्यवसायस्ते प्रकृतिस्त्वा नियोक्ष्यति स्वभावजने कौन्तेय निबद्धस्वेन कर्मणा कर्तुं नेष्यसि
यन्मोहात् करिष्यस्य वशोऽपि यत् तत् ईश्वरः सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति भ्रामयन् सर्वभूतानां यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गुह्यात् गुह्यतरं मया विमृश्येतदशेषेण यथैच्छसि तथा कुरु सर्वगुह्यतमं भूयः शृणु मे परमो वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितम् मन्मना भव मद्भक्तः मद्याजी मां नमस्कुरु मामे वैशसि सत्यन्ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः इदन्ते न तपस्काय न भक्ताय कदाचन न च शुश्रूषवे वाच्यं न च मायोऽभ्यसूयति यैतन् परमं गुह्यं मद्भक्तेष्वभिधास्यसि मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामे वैष्यस्य संशयः न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविथा न च मे तस्मात् अन्यः प्रियतरो भुवि अद्येष्यते च य इमं धर्मं संवादमावयोः ज्ञानयज्ञेन तेनाहं तिष्ठस्यामिति मे मतिः श्रद्धावाननसूयश्च शृणुयादभियो नरः सोऽपि भक्तः शुभाल्लोकान् प्राप्नुयात् पुण्यकर्मणां कच्चिदेतच्छ्रुतं पार्थ त्वैकाग्रेण चेतसा कच्चिदज्ञानसम्मोहः प्रणष्टस्ते धनञ्जय अर्जुन उवाच नष्टो मोहस्मृतिर्लब्धा त्यक्त तत्प्रसादान्मयाच्युत स्थितोऽस्मि गतसन्देहः हरिष्ये वचनं तव सञ्जय उवाच इत्यहौ वासुदेवस्य पार्थस्य च महात्मनः संवादमिममशौषम् अद्भुतं रोमहर्षणम् व्यासप्रसादात् श्रुतवान् एतत् गुह्यमहं परं योगेश्वरात् कृष्णात् साक्षात् कथयतः स्वयम्
राजन् संस्मृत्य संस्मृत्य संवादमिममद्भुतम् केशवार्जुनयोः पुण्यम् हृष्यामि च मुहुर्मुहुः तच्च संस्मृत्य संस्मृत्य रूपमत्यद्भुतं हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वर कृष्ण यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवानीतिर्मतिर्मम ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे मोक्षसंन्यासयोगो नाम 18 सर्वकृष्ण